लक्ष्मणिपतिसन्तज्ञातय मम स्वाहा इदम् अर्घ्यं। अम ईजर्नायिकवृते राजानमौपन्तिका हरिष्मपतिसन्तज्ञातय मम स्वाहा इदमर्घ्यं। अम ईजर्नायकब्रूते राजानमौपन्तिका आयुष्मायुपते दन्तज्ञातय मम स्वाहा इदमर्घ्यं। अम ईजर्नायकब्रूते राजानमौपन्तिका आयुष्मायुपते दन्तज्ञातय मम। अहम् एकम् ईशेव विष्णुत्वानयतो इति प्रथमं द्वयोर्धि विष्णुत्वानयतो इति द्वितीयं त्रीणि त्वदा विष्णुत्वानयतो इति तृतीयम्। अहं चतुष्पे विष्णुत्वानयतो इति चतुर्थं पञ्चऋतुभ्य पञ्चपाशभ्य विष्णुत्वानयतो इति पञ्चमं षड् विष्णुत्वानयतो इति पञ्चमं शाके सप्तदाव सामवृतनुभव इति सप्तामम्। अच्छा, इंद्रावो क्या ना पसंद? हाँ, सुन्दरीव प्रध्वनस्वाद घनास्वादं प्रयं जीवा। अहं स्मं दोरीमा मन्स्वादे मङ्गल्ये शुभवासरे मखमुखे देवग्निसख्ये युते सद्धर्म प्रतिपालने विधिवसा सत्मानसे सम्प्रदां सस्मे च फलमृतं च विभवं मयाशिषाम्। उठे ने बाबू, उठे ने। हाँ, कल्याणीं कुलपालिनी भव सदा गार्हस्थ धर्माश्रमे। बसेन, बसेन, जा पजाडो। ଦୁରିଆ ରୁହ, ଟିକେ ରାସ୍ତା ଛାଡ଼ି ନିଅ ବୁଝିବ। ଟିକେ ସାମ୍ନାକେ ପଳେଇ ଆସ। ଇଆଡ଼େ କିଣି କେତେ କିନ୍ଦ୍ରା ଆଡ଼େ ମୁଡ଼ିଆ ଡୁମର ଦେଖ, ଏଟା ସେଟିଂ କରି ନା। ହଁ, କନା ପକେଇ ମୁଡ଼ିଆ ଟିକେ ମାରି କିଶୋର ନାମ ଧେୟସ୍ୟ ଦଷ୍ଟवर्यायां पाणिग्रहणतया चक्षुणं सर्वसुकृतमस्तु जन्यूनं जच्चातिरिक्तं जगन्नाथा वा भगवस्त्री वासनप्रसादात् परिपूर्णमस्तु, सिद्धमस्तु। शुभं शुभं भवतु, शुभं भवतु, शुभनिहितं भवतु इति आशीर्वादं भाक्रियते।